ఎంతోమంది రాజకీయ నాయకులు ఈ రాజశ్యామలాదేవి పూజను చేసి అధికారాన్ని అధిరోహించారు అలాంటి రాజశ్యామలాదేవి అష్టోత్తరం విందాం ఈ రాజశ్యామలాదేవి దశమహా విద్యలలో ఒకరు పది మంది తాంత్రిక దేవతలు మరియు హిందూ దైవిక దేవతల తల్లి యొక్క అంశే ఆమె సంగీతం మరియు అభ్యాసానికి దేవత అయిన సరస్వతి యొక్క తాంత్రిక రూపం మాతంగి వాకు సంగీతం జ్ఞానం మరియు కళను నియంత్రిస్తుంది అతీంద్రియ శక్తులను పొందడం ముఖ్యంగా శత్రువులపై నియంత్రణ సాధించడం ప్రజలను తన వైపు ఆకర్షించడం కళలపై పట్టు సాధించడం మరియు అత్యున్నత శక్తి జ్ఞానాన్ని పొందడం కోసం ఆమెను ఆరాధన చేయవలేను ఆమె ఆరాధన చేయుట వలన విద్యాభ్యాసము మరియు జ్ఞానశక్తి పెంపొందించుకుంటారు मातङ्गे नमः ॐ सिद्धिरूपाये नमः ॐ योगिन्ये नमः ॐ भद्रकाळ्यै नमः ॐ रमाये नमः भवान्य नमः भयप्रीतिदाय नमः ॐ भूतियुक्ताय नमः ॐ भवाराधिताय नमः ॐ भूतिसम्पत्कर्ये नमः ॐ जनाधीशमात्रे नमः ॐ धनाघारदृष्टये नमः ॐ दनेशार्चिताय नमः ॐ धीरवासिन्ये नमः ॐ वराङ्ग्यै नमः ॐ प्रकृष्टाय नमः ॐ प्रभारूपिण्यै नमः ॐ कामरूपाय नमः ॐ प्रहृष्टाय नमः ॐ महाकीर्तिदाय नमः ॐ कर्णलाल्यै नमः ॐ कराळ्यै नमः ॐ भगाघोररूपाय नमः ॐ नमः ॐ भगत्याय नमः ॐ भगप्रीतिदाय नमः ॐ भीमरूपाये नमः ॐ महाकौशिके नमः ॐ कोशपूर्णाय नमः ॐ किशोर्ये नमः ॐ किशोरी किशोरीकिशोरप्रियानन्दैहाय नमः ॐ महाकारणाय नमः ॐ कारणाय नमः ॐ कर्मशीलायै नमः ॐ कपालिन्ये नमः ॐ प्रसिद्धायै नमः ॐ महासिद्धदण्डायै नमः ॐ मकार य नमः ॐ मानरूपाय नमः ॐ महेश्ये नमः ॐ महोल्लासिन्यै नमः ॐ लास्यलीलायाङ्गे ॐ क्षमाय नमः ॐ क्षेमलीलाय नमः ॐ क्षपाकारिण्यै नमः ॐ अक्षयप्रीतिदाभूतिसत्यात्मिकाय नमः ॐ भवाराधिता भूतिता सत्यात्मिकायै नमः ॐ प्रभोद्भासिताय नमः ॐ भानुभास्वत्कर्याय नमः ॐ चलत्कुण्डलायै नमः ॐ कामिनीकान्तयुक्ताय नमः ॐ कपालचालयाय नमः ॐ कालकोद्धारिण्यै नमः कदम्बप्रियाय नमः ॐ कोटर्ये नमः ॐ कोटदेहाय नमः ॐ क्रमाये नमः ॐ कीर्तिदाय नमः ॐ कर्णरूपायै नमः ॐ काङ्क्षे नमः ॐ क्षमाङ्ग्यै नमः ॐ क्षयप्रेमरूपायै नमः ॐ क्षपाय नमः ॐ क्षयाक्षयाय नमः ॐ क्षयावाय नमः ॐ क्षयाप्रान्तराय नमः ॐ क्षवत् कामिन्ये नमः ॐ क्षारिण्ये नमः ॐ क्षीरपूषाय नमः ॐ ॐ श्याङ्कर्यै नमः ॐ श्याकम्भर्ये नमः ॐ श्याकदेहाय नमः ॐ महाश्याकायज्ञाय नमः ॐ फलाप्राशकाय नमः ॐ शकाह्वाशकाख्यासखाय नमः ॐ शकाङ्क्षतोर नमः ॐ सुरोषाय नमः ॐ सुरेखखाय नमः ॐ महा शेषयज्ञोपवीतप्रियाय नमः ॐ महाशेषयज्ञोपवीतप्रियाय नमः ॐ जयन्ति जया जाग्रतयोग्यरूपाय नमः ॐ जयाङ्गाय नमः ॐ जपध्यानसन्तुष्टसंज्ञाय नमः ॐ जयप्राणरूपायै नमः ॐ जयस्वर्णदेहायै नमः ॐ जय

ॐ जगद्रक्षणाय नमः ॐ स्वधा औषढन्ताय नमः ॐ विलम्बा विलम्बाय नमः ॐ षडाङ्गाय नमः ॐ महालम्भरूपा आशिहस्ताप्तारिण्यै नमः ॐ महामङ्गलायै नमः ॐ मङ्गलप्रेमकीर्त्यै नमः ॐ निशुम्भाक्षिधायै नमः ॐ शुम्भदर्पापहाय नमः ॐ आनन्दबीजाक्तस्वरूपाय नमः ॐ आनन्दबीजामुक्तिस्वरूपाय नमः ॐ स्वरूपाय नमः ॐ चण्डमुण्डापदायै नमः ॐ मुख्यचण्डायै नमः ॐ प्रचण्डा प्रचण्डा महाचण्डवेगायै नमः ॐ चलच चामराये नमः ॐ चामराचन्द्रकीर्तिन्यै सुचामीकराय नमः ॐ चित्रभूषोज्वलाङ्ग्यै नमः सुसङ्गीतगीतायै नमः ॐ मातङ्ग्यै नमः इति श्रीराजमातङ्गी अथवा श्रीश्यामलाष्टोत्तरशतनामावळिं सम्पूर्णम्